श्रीमहागणाधिपतये नमः ध्यानम् योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि अथ पातञ्जलयोगसूत्राणि अथ प्रथमः समाधिपादः अथ योगानुशासनं योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुस्वरूपेऽवस्थानं वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टाक्लिष्टाः प्रमाणविपर्ययविकल्पनिद्रास्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठं शब्दज्ञानानुपातीवस्तु शून्यो विकल्पः अभावप्रत्ययालम्बनावृत्तिर्निद्रा अनुभूतविषया सम्प्रमोष अभ्यास वैराग्याभ्यान्तरोधः तत्र स्थितौ यत्नाभ्यासः स तु दीर्घकालनैरन्तर्यसत्कारा सेवितोः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यं तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यं विचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वस्संस्कारशेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानां श्रद्धा वीर्य इतरेषाम् तीव्रसंवेगानामासन्नः

अधिष्ठान संशय प्रमादालस्य विरति भ्रांति दर्शना लब्ध भूमि कत्वान अवस्थितत्वानि चित्त विक्षेपास्तेन्तरायाः दुःख दौर्मनस्यांगमे जयत्व श्वास प्रश्वास विक्षेप तत्प्रतिषेधार्थमेकतत्वाभ्यासः मैत्री करुणा मुदिपेक्षाण सुख दुख पुण्य पुण्य विषयाण भावनाचि प्रसादन प्रच्छन विधारणाभ्याण से विषयवती प्रवृत्तिरुत्पन्ना मनस स्थित निबंधिनी विशोकावा वा चित्त विशो स्वप्न शीकार क्षीणवृत्तेरभिजात मणेर्ग्रहीतृग्रहण ग्राह्यु तत्थ तदंजनता सपत्ति त्र शब्दार्थ ज्ञान विकल्प संकीर्ण स वितर्का सपत्ति स्मृति परिशुद्ध स्वरूप शून्य वार्थमात्र

राज्य संस्कार संस्कार प्रतिबंधी तस्यापि निरोधे सर्व निरोधा निर्बीज समाधि इति पातंजल योग सूत्रेषु प्रथमः समाधि